ஸ்ரீ குருபியோனமாக அனைவருக்கும் நமஸ்காரம் ஸ்ரீ சங்கர ஜெயந்தியை ஒட்டி இன்று வளர்ப்புறை சஷ்டி மற்றும் நட்சத்திரம் கூடிய நாள் இந்த தினத்தில் நாம் வணங்கி ஸ்ரீ ஸ்ரீ அருளிய பாராயணம் செய்யலாம் தமது நோய் தீரம் மட்டுமல்லாமல் நம் போன்றோரது கஷ்டங்களும் குறைகளும் பிணிகளும் தீர்ந்து பூரண நலம் பெற வேண்டி ஆதிசங்கரர் தமது திருவாய் அலர்ந்த அருளியது புனிதமான ஸ்ரீ சுப்பிரமணிய பூஜங்கம் இந்த ஸ்தோத்திரத்தை பல மகான்கள் மந்திரமாக மந்திரமாகஷதமாகவே நினைத்து பாராயணம் செய்கிறார்கள் இது பிறவி பிணி தீர்க்கக்கூடியது சத்ருஜயம் தரக்கூடியது மனக்கவலை போக்கக்கூடியது எப்பேற்பட்ட மகா ரோகங்களும் தோஷங்களும் போக்கக்கூடியது ஸ்ரீ முருகப்பெருமானின் அருளால் சகல சௌபாகியமும் தரக்கூடியது என்பது கண்கண்ட உண்மை இந்த நன்னாளில் நாம் சுப்பிரமணிய புஜங்கமும் மற்றும் புனர் பூசமாதலால் ஆதிசங்கரர் அருளிய ராகவாஷ்டகமும் பாராயணம் செய்து பலன் பெறுவோம் ஆதிசங்கர் அருளிய ஸ்ரீ சுப்பிரமணிய புஜங்கம் सदा बालरूपापि विघ्नान् दृहन्त्रि वक् पि पञ्चास्य मान्या विदीन्द्रादिमृग्या गणेशा विदामि विदत्तां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्तं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्याहृदि द्योतते मे मुखान्निस्सरन्ति गिरश्चापि चित्रम् मयूरादिरूढं महावाक्यगूढम् मनोहारिदेहं मखचित्तगेहम् महीदेवदेवं महा महादेवबालं महादेवजे लोकपालम् यदा सन्निधानं गता मानवामि भवाम्बोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे आस्ते तमिडे पवित्रम् पराशक्तिपुत्रं यदाब्दे तरङ्गालयम् यान्ति तुङ्गस्तदैव पदः सन्निधौ सेवताम् मे इतीवोर्मिपङ्क्तिर्नृणाम् दर्शयन्तं सदा भावये कृत्सरोजे गुहन्तं गुहन्तम् गिरौ मन्निवासे नरा येदिरूढास्तदा पर्वते राजते ते दिरूढाः इतीव ब्रुवन् गन्धशैलादिरूढः स देवो मुदे मे सदा षण्मुकोऽस्तु मकाम्बोदितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाक्यशैले गुहायां वसन्तम् स्वासा लसन्त जनार्ति हरन्त श्रयामो गुहन्तं लसत् स्वर्न गेहे नृणां कामदोहे सुमस्तोमसञ्चन्न माणिक्यमञ्चे समुद्यत् प्रकाशम् सदा भावये कार्तिकेयं सुरेशम् रणद्धं सके मञ्जुलेऽत्यन्त शोणे मनोहारि लावण्यपीयूषपूर्णे पूर्णे मनशट्पदो मे भव सदा मोदतां स्कन्दते पादपद्मे सुवर्णा भ दिव्याम्बरैर्भासमाणां क्वणत् मे कलाशोभमानाम् लसद्दे मपट्टेन कटिम्बावये स्कन्दते दीप्यमानाम् पुलिन्देशकन्यागणाभोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागम् नमस्यां यकं तारकारे तवोरस्त्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भषुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्रान् शौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदाशन्मृगाङ्का यदि स्युः समुद्यन्तये स्थिताश्चेत् समन्तात् सदा पूर्णबिम्बा कलङ्कैश्च हीनास्तदा त्वन्मुकानां ब्रुवे स्कन्दसाम्यम् स्फुरन् मन्दकासैः सहंसा नि चञ्चत्कटाक्षावलिभृङ्गोज्ज्वलानि सुधास्यन्दिबिम्बाधराणि शूनो तवालोकये षण्मुखाम्बोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन् दिशो द्वादशस्वीक्षणेषु मयिषत्कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेसि जीवेति शब्दा जपन्मन्त्रमीशो मुदा जिग्रतेयान् जगद्वारभृद्भ्यो किरीटो किरीटोज्वलेभ्यो नमो मस्तकेभ्यः पुरद्रत्नकेयूरहाराभिरामश्चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासा करे चारु शक्तिः पुरारेस्तनूजः इहायाहि वत्सेतिहस्तान् प्रसार्याह्वयत्यादरा शङ्करे मातुरङ्कात् समुत्पत्यतातम् श्रयन्तम् कुमारम् हराश्लिष्टगात्रम् भजे बालमूर्तिम् कुमारे शसूनो गुहस्कन्दसेनापते शक्तिपाणे मयूरादिरूढ पुलिन्दात्मजाकान्तभक्तातिहारिन् प्रभोतारकारे सदा रक्ष मान्त्वम् प्रशान्तेन्द्रिये नष्ट विचेष्टे कपोद्गारि वक्त्रे भयोद्कम्पि गात्रे प्रयाणोन्मुखी मय्य दयालो भवाग्रे कृतान्तस्य दूतेषु चण्डेषु कोपाद्दहच्चिन्दी बिन्दीति मां तर्जयत्सु मयूरम् समारुह्य मा पुरःशक्तिपाणिर्ममायाहि शीघ्रं प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं क्षमोऽहं तदानीं कृपाब्धि न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्ड भोक्ता त्वया शूरनामाहतस्तारक सिंहभक्त्रश्च दैत्यः ममान्तर्हृदिस्थं मन क्लेशमेकम् नखं सिप्रभोकिं करोमि क्वयामि अहं सर्वदा दुःखबारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक् तिरोदम् सदा क्लप्तबादम् ममादिम् द्रुतम् नाशयो मा सुतत्वम् अपस्मारकुष्टक्षया महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिम् विलोक्य क्षणातारकारि द्रवन्ते

पुस्तस्य भृत्यम् गुहे सन्तुलीना ममाशेषावाः मुनीना मुताहो नृणाम् भक्तिभाजामभीष्ट सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदानि गुहादेवमन्यम् न जाने न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वात गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगाः पक्षिणो दंशकाये च दुष्टास्तता व्यादयो बाधका मदङ्गे भवच्छक्ति दूरे विनश्यन्तु ते चूर्णितक्रौ च शैल जनित्री पिता च स्वपुत्रापराधम् सखे तेन किम् देवसेनादिनाथ अहम् चातिबालो भवान् लोकता तत् क्षम स्वापराधम् समस्तम् महेश नमः केकिने शक्ति तये चापितुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमस्सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमं जयापारदामं जया, जया मोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जय त्वं सदा मुक्तिदानेशसूनो भुजङ्गाक्यवृत्तेन क्लप्तं स्तवम्यः पठेद् भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुर्लभेत् स्कन्दसायुज्य मन्ते न भुजङ्गाक्यवृत् तेन क्लप्तं स्तवं यः पठेद् भक्ति युक्तो गुहम् सम्प्रणम्य सपुत्रान् कळत्रम् धनम् दीर्घमायुर्लभे स्कन्दसायुज्य मन्ते इति श्रीमच्छङ्कर भगवतः कृतौ श्री सुब्रह्मण्य भुजङ्गस्तोत्रम् सम्पूर्णम् श्रीगुरुभ्यो नमः अदिशङ्कर इयट्रिय श्रीरागवाष्टकम् भुवनगुप्तये ब्रह्मणार्चितम् दशरथालय व्यक्तिमागतम् जनक नन्दिनी लक्ष्मणान्वितं भज मनः कमललोचनं पापमोचनं स्वजनरञ्जनं रञ्जनम् दैत्यभञ्जनम् षडरिमर्दनं बोधवर्धनम् भजमणः सदा राममद्भुतम् सुरपतिं ह्ययोध्यापुरे वरि सुरतरुस्थले मण्डपान्तरि मणि यासने सम्यगास्तितं भजमणः सदा राममद्भुतम् अगणितौजसं दण्डसागरं प्रणततापसं साधु मानसम् अमितवाससं पीतवाससं भजमनः सदा राममद्भुतम् अमरकिन्नरैः सिद्धचारणैर्मुनिवरैर्नरैरप्सरोगणैः परमविद्यया सम्यगर्चितं भजमणः सदा राममद्भुतम् मदनकोटिसौन्दर्य चरणभक्तिवा कामदोहनम् हृदय पङ्कजे ध्यात्महृत्पदम् भजमणः सदा राममद्भुतम् चरितविस्तरं कोटिभेषजम् त्रिदश विश्रुतं नाम संस्थितम् जपति शङ्करो वाप्त तत्परं भजमणः सदा राममद्भुतम् एतदद्भुतम् राघवाष्टकम् प्रतिदिनम् पटेद् भक्तिपूर्वकम् तनुमिमां यताहेय कञ्चुकम् विरह यल्लभे ज्योतिरात्मकम् एतदद्भुतम् रागवाष्टकम् प्रतिदिनम् पटेद् भक्तिपूर्वकम् तनुमिमां यताहेय कञ्चुकम् विरह ज्योतिरात्मकम् इति श्री शङ्कराचार्य कृतम् सम्पूर्णं श्रीगुरुभ्यो नमः हरिः ओम्